ज्ञानकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। सर्वत्र नमो नमः। मम नाम बलराम मंडल। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री महाराजा रणवीर सिंह परिसरस्य शिक्षाशास्त्र विद्याशाखाया द्वितीय वर्षस्य छात्र अस्मि। मम विषय अस्ति जीवनपद्धतिरूपेण योगः। अयि मान्याः, भवन्तः सर्वे जानन्ति पातञ्जलि योगसूत्रे भगवान् पातञ्जलिना उक्तं योगः चित्तवृत्ति निरोधः, अर्थात् चित्तवृत्तीनां निरोधः एव योगः इति सिद्धान्तः। तर्हि इदानीं प्रश्नः आगच्छति, चित्तवृत्तिः इति किम्? अस्मिन् सन्दर्भे भगवान् पतञ्जलिना उक्तं तदाकाराकारौ विषयाणाम् आकारग्रहणम् एव चित्तवृत्तिः, अर्थात् चित्तवृत्ति विषयाणाम् आकारग्रहणे सहायिका रूपेण भवति। चित्तवृत्ति विना मानवः किमपि कार्यं सम्यक्तया कर्तुं न पारयति। एकम् उदाहरणम् अभिज्ञानशाकुन्तले मिलति यदा शकुन्तला स्वधर्मपितुः आश्रमे आसीत् तदा महर्षि दुर्वासा एकस्मिन् दिवसे आगतवान्। श्रापं च दत्तवान्, परन्तु शकुन्तला न ज्ञातवती। तदा सखी कथयति, भो सखी, भवत्याः ध्यानं कुत्र? महर्षि श्रापं दत्तवान्, भवती न ज्ञातवती। तदा शकुन्तला उक्तवती, सखी, मम चित्त अन्यत्र आसीत्, अतः न ज्ञातवती। अतः चित्तस्य एकाग्रता वा चित्तोपरि नियन्त्रणम् आवश्यकं भवति। अतः योगः चित्तनियन्त्रणे महत्त्वपूर्णं प्रविधिरूपेण कार्यं करोति। भगवान् पतञ्जलेः आशयः द्वितीयं पक्षमस्ति। इदानीं समये मानवाः विभिन्नेभ्यः रोगेभ्यः पीडिताः सन्ति। तेषां रोगाणां निवारणाय योगगुरु रामदेवः अष्टाङ्गयोगस्य एकपक्षरूपेण अनेन एव जनाः रोगाणां दूरीकरणं सफलाः इति सर्वे जानन्ति। अतः अष्टाङ्गयोगस्य आसनम् इति एकः पक्षः एव जनान् बहुकल्याणं यथा रोगाणां निवृत्ति, मानसिक शान्ति, आत्मोन्नति दृश्यते भवति च। अतः वक्तुं शक्यते यत् मानवानां सर्वविध कल्याणाय सर्वपक्षाणां विकासाय आरोग्याय प्रदानाय च योगस्य महती भूमिका वर्तते। पुनश्च श्रीमद्भगवद्गीतायां भगवान् उक्तं योगः कर्मसु कौशलम्, अर्थात् योगः अस्माकं जीवने किं कर्म करणीयं किं कर्म अकरणीयम् इति सूचयन्ति। किं कर्म उचितं वर्तते, किं कर्म अनुचितं वर्तते इत्यनयोः निर्धारणम् अपि करोति। अस्माकं भारतीयज्ञानपरम्परायां सिद्धान्त आधारितज्ञानः वर्तते इति बुद्धिजीविनः कथयन्ति, परन्तु एतत् अर्थसिद्धं वर्तते। सत्यम् इदं यत् सैद्धान्तिकज्ञानैः सह कौशलात्मकज्ञानं प्रति सम्पादनं प्रेरणैः च योगः एव करोति।